ॐ शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। ॐ गणानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम्। ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अथात पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। हरिः ॐ। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तैषः शिवतमा शिवं बभूव ते धनुः शिवा शरव्या या तव तया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय। नम ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपैतु मृत्युरमृतन् आगन्वैवस्वतो नु अभयं कृणोतु। पर्णं वनस्पतेरिवाभिनश्यतागुं रयः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। शिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरसरुद्रोमा विशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु योषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्।
संवर्ताग्नतटिप्रदीप्तकनकप्रस्पद्यतेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरघं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। ओ नमो भगवते रुद्राय। नम ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ मम अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभ्रवराञ्जनद्युतिनिवं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्घीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनातिभवे भवस्वमां भवोद्भवाय नमः। प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेणप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्राधिमरुद्गणैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। ॐ नमो भगवते रुद्राय। सिं ॐ पश्चिममुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणसंसक्तकर्णोत्पलं स्निग्धं बिम्बपलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम्। ॐ नमो भगवते रुद्राय। वां ॐ उत्तरमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ यम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः। ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं कव्यापि तेजोमयम्। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वमुखाय नमः। पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वो ह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान्नीललोहितः ऊर्ध्वेतिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमच्चये हेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकशीः शिखायै नमः। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसि ललाटाय नमः। अगुंसत्सुषद्वसुरन्तरिक्षसद्दोता वेदि सदतिदुर्दुरो नसतु नृषद्वरसदुतसब्जोमसतब्जा गोजारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः। त्र्यम्बकैजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु नेत्राभ्या नमः। नमस्रुत्याय च पथ्याय च मक्काट्याय च नेप्याय च नमस्सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्या नमः। मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः
वीरान्मानो रुद्रभामितो बदीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अपतत्यदनुस्त्वगुं सहस्राक्षसिते शुधे निशीर्यशिल्याणां मुखाशिवो नः सुमना भवा मुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपस्थिताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्तवायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मीडिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मणिबन्धाभ्यां नमः एतेर्दानि प्रसरन्ति सृकाबन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अंगुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्यः नमः अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यां नमः ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्खिरिकेभ्यो देवानागुंसयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्योरधकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विज्युं धनुःकपर्दिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आबुरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातप्रचरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां नाभ्यै नमः मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विशिकाशक्कबद्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सचिराजातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सुवरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवोरुद्धरिरिषः ऊरुभ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवत तदन्वा पिनाकहस्तकृत्यवासाः जानुभ्यां नमः सगुं सृष्टसि सोपा बाहुशुद्ध्यो ऊर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीयारदेन रक्षोहा मित्रागुम् अपबाधमानः जङ्गाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्यश्रद्धस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पदां पतिरक्षय ऐलवृधा युव्युधः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वाञ्जम्बयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो भिल्मिने च कवचिने च नमः श्रुताय शुश्रुतसेनाय च उपकवचाय नमः
नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वौषटो प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोर्ध्यां याश्च ते हस्तैषवपराता भगवो वपाम् अस्त्राय पटो यजेतावन्तश्च भूयाघुंसश्च दिशो रुद्राभितस्तिरे तेषाघुं सहस्रयोजने वधन्वानि धन्मसि इति दिग्बन्धः। ओं नमो भगवते रुद्रायेति नमस्कारान्यसेतु। ओं मूर्ध्यै नमः, नम नासिकायै नमः, ओं ललाटाय नमः, भं मुखाय नमः, गं कण्ठाय नमः, वं हृदयाय नमः, तें दक्षिणहस्ताय नमः, रुं वामहस्ताय नमः, ध्राम्नाभ्ये नमः, यं पादाभ्यां नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। पादाभ्यां नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। ऊर्भ्यां नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। हृदयाय नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। मुखाय नमः। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। मूर्ध्यै नमः। ओम अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्रीश्छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः। हंसाम् अङ्गुष्ठाभ्यो नमः। हंसीं तर्जनेभ्यो नमः। हंसो मध्यमाभ्यो नमः। हंसैम् अनामिकाभ्यो नमः। हंसौं कनिष्ठिकाभ्यो नमः। हंसः करतलकरुष्ठाभ्यो नमः। हंसां हृदयाय नमः। हंसीं शिरसे स्वाहा। हंसों शिखायै वषटो। हंसैं कवचाय हुं। हंसौं नेत्रत्रयाय वौषटो। हंसहस्राय पटो। ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः। गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तं नमामि हंसं परमात्मरूपं। देहो देवालयः प्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेतु। हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः। हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात्। हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत्। ॐ भूर्भुवस्सुवः। ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रं उवेणुचक्रं पुरोहोतमिन्द्रगुस्वस्ति नो मघवादात्विन्द्रः। ॐ नमो भगवते रुद्राय। ॐ पूर्वदिग्भागे इन्द्राय नमः। ॐ भूर्भुवस्सुवः। ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाशिष्ठाः यजिष्ठो वह्नितमस्सोऽशशानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो। ॐ नमो भगवते रुद्राय। नम ॐ आग्नेयदिग्भागे अग्नये नमः। ॐ भूर्भुवस्सुवः। ॐ सुगन्धः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यसिञ्चन्त देवाः तदस्य चित्रकुं हविषा यजामा। ॐ नमो भगवते रुद्राय। ॐ दक्षिणदिग्भागे यमाय नमः। ॐ भूर्भुवस्सुवः। ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिश्च सातयित्या नमो देवि निवृते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय। भं ॐ निवृत्तिग्भागे निवृतये नमः। ॐ भूर्भुवस्सुवः। ॐ घं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धुरुसगुं समान आयुप्रमोषीः। ॐ नमो भगवते रुद्राय। गं ॐ पश्चिमदिग्भागे वरुणाय नमः।
ॐ भूर्भुवस्सुवः ॐ वं आनो नियुद्भिस्सतनेभिरध्वरं सहस्रनेभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व योऽयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं ॐ वायुवदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं तमीश आनञ्जगतस्तस्तु षष्पतिं धियञ्जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्रुधे रक्षिता पायुरदब्धस्वस्तये ॐ नमो भगवते रुद्राय रुं ॐ ईशानदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ ध्रां अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये बरहूतौ शशोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथ्वीभवान् वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रपवितारमिन्द्रकं हवे हवे सुहवगुं सूरमिन्द्रं हुवेनुचक्रं पुरोहोतमिन्द्रगस्वस्ति नो मघवादात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाचेष्टाः यजिष्ठो वह्नितमसोऽशशानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्वप्नपन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजामां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्छसातयित्या नमो देवि निरुते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निरुतिग्भागे मुखस्थाने निरुतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविद्भिः अहेडमानो वरुणेह बोधृसगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुद्भ्यस्तनेभिरद्धरं सहस्रनेभयुपयाहि यज्ञं वायोहस्मिन् हविषमादयस्व योऽयं पात स्वस्तिभिः सदा नः
नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमं व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ओ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमेश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं पोषानो यदा वेदसामसद्धृधे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओ नमो भगवते रुद्राय ॐ ईशानदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये बलभूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवीपवानृक्षरा निवेशनीं यच्चाणः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ओ नमो भगवते रुद्राय ॐ शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ओ नमो भगवते रुद्राय आं ॐ शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोषि प्रसेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ओ नमो भगवते रुद्राय इं ॐ भूर्भुवस्सुवरो मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ओ नमो भगवते रुद्राय ईं ॐ भूर्भुवस्सुवरो ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उषिगसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ओ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अंगारिरसिबंबारी रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ओ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो कर्णयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुं अवस्युरसितुवस्वान् रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ओ नमो भगवते रुद्राय रुं ॐ भूर्भुवस्सुवरो मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रूं सन्ध्यूरसिमाज्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ओ नमो भगवते रुद्राय रूं ॐ भूर्भुवस्सुवरो कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ लृं सम्राडसि कृशाणो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ओ नमो भगवते रुद्राय लृं ॐ भूर्भुवस्सुवरो बाहुस्थाने रुद्राय नमः
ॐ भूर्भुवस्सुवः ॐ ह्रूं परिषद्ध्योऽसि पवमानो रौद्रेणानीकेन पाहि मा आग्नेय पिपृहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ॐ भूर्भुवस्सुवरो हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं पृथक्वासि नवस्वा रौद्रेणानीकेन पाहि मा आग्नेय पिपृहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरो नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असंवृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्नेय पिपृहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरो कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ॐ पृथदामासि सुवर्ज्योतिरौद्रेणानीकेन पाहि मा आग्नेय पिपृहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ॐ भूर्भुवस्सुवरो ऊरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ॐ ब्रह्मज्योतिरसि सुवद्धामा रौद्रेणानीकेन पाहि मा आग्नेय पिपृहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ॐ भूर्भुवस्सुवरो जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अजोऽस्येकपात्रौद्रेणानीकेन पाहि मा आग्नेय पिपृहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अहिरसि बुद्ध्यो रौद्रेणानीकेन पाहि मा आग्नेय पिपृहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो पादयोस्थाने रुद्राय नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतसाकिनी डाकिनी अग्निसर्पस्वापदं शत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु मनो ज्योतिर्यशदामाज्यं विच्छिन्नै यज्ञगुं समिमं दधातु या यष्टा वशसो निमुचस्तथा सन्ददामि हविषा घृतेनां गुह्याय नमः अबो ओद्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुषासं यह्वा इव प्रवयामुज्जिहाना प्रवानवस्य स्रतेनाकमच्चा नाभ्यै नमः अग्निर्मूर्धा दिवक्ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सिजिन्वतीं हृदयाय नमः मूर्धानं दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमतिनिञ्जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्यतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्ट्यं ददव्याववस्वां शिरसे नमः ब्रह्मा आत्मन् वदसृजतां तदकामयतां समात्मना पद्येति आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै दशमगुं हूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो हवै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो हवै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो हवै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो हवै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः
आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै चतुर्दगं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीत् त्वं वै मे नेदिष्टुगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान्नुहैनागश्चतुर्हूतार इत्याचक्षते तस्मा शुश्रूषपुत्रा नागुं हृदयतमः नेदिष्टो हृदयतमः नेदिष्टो ब्रह्मणो भवति एवं वेद आत्मने नमः। येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संयतमनुसयन्ति प्रायणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्मा आन्यपशो मनीषिणो यज्ञे कृण्वन्ति उददेषु धीराः यदपूर्वै यक्षमन्तप्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो द्विजश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु शुशारदिरस्वानि वयन्मनुष्या आन्ये नीयते भीषुभिर्वाजिन इव वृत्रतिष्ठन् यदजरञ्जिविष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मग्गश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनाभमाय्यं दशपञ्चत्रिगुंशतै यत्परञ्च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु ये नद्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनस्सिव सङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यतो सूक्ष्मा सूक्ष्मतरं ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु एकाशदशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनस्सिव सङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निसित्तेष्टकास्तगुं शरीरं तन्मे मनस्सिव सङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनस्सिव सङ्कल्पमस्तु यस्थ्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतुमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो देशस्तन्मे मनस्सिव सङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामादर्वश्च तन्मे मनस्सिव सङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवस्सुचिः यः सर्वे सर्ववेदैश्च तन्मे मनस्सिव सङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनस्सिव सङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनस्सिव सङ्कल्पमस्तु गोविर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनस्सिव सङ्कल्पमस्तु त्र्यम्बकैर्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनानुद्योर्मुक्षीयमामृतात् तन्मे मनस्सिव सङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनस्सिव सङ्कल्पमस्तु
कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनःशिवसङ्कल्पमस्तु। विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवत विश्वतस्पातु सम्बाहुभ्यान्नमतिसम्पतत्रैद्या वा पृथिवी जनयन् देव एकस्तन्मे मनःशिवसङ्कल्पमस्तु। चतुरो वेदानधीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनःशिवसङ्कल्पमस्तु। मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदीर्हविस्मन्तो नमसा विधेमते तन्मे मनःशिवसङ्कल्पमस्तु। मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्धरीशस्तन्मे मनःशिवसङ्कल्पमस्तु। ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनःशिवसङ्कल्पमस्तु। कद्रुद्राय प्रचेतसे मीडिष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्येश्रुद्धस्तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु। ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुद्ध्या उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवस्तन्मे मनःशिवसङ्कल्पमस्तु। यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव ययीसे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु। या आत्मदा बलदा यस्य विश्व उपासते पशसै यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु। यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु। गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनःशिवसङ्कल्पमस्तु। नमकं चमकं चैव पुरुषोक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनःशिवसङ्कल्पमस्तु। यैदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनःशिवसङ्कल्पमस्तु। ओ नमो भगवते रुद्राय शिवसङ्कल्पगुंहृदयाय नमः। ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतयच्च भव्यम् उतामृतत्तस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्ववदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विस्वङ्घ्यक्रामतो शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिष्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्म यद्मश्चरद्धभिः सप्तास्यासन् परिदयः तिस्सप्तसमिधकृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं परेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषराज्यं पशुगुस्तागुश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामानि जिज्ञरे छन्दागुं च यज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गावोह यज्ञरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावोरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः
ऊरू तदस्य द्वैस्यः पद्यागुं शूद्रो अजायतां चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशस्त्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारां चक्रप्रविद्वान् प्रदिशस्ततस्रः तमेवं यद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः। ओ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा। ॐ अद्भ्यः सम्भूतपृथिव्येर्साच्चां विश्वकर्मणः संवर्तताधिं तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्चाय ब्राह्मये वृषं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनव्यात्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणाम्। ओ नमो भगवते रुद्राय उत्तरनारायणगुं शिखायै वषट्। ॐ आशुस्सिशानो वृषभो न युग्मो घनः क्षोभनरशर्षणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगुं सेना अजयः साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्च्यवनेन दुष्णुना तदिन्द्रेण जयतसः सह द्वैयुधो नरहिषुहस्तेन वृष्णां सैषुहस्तैः सनिसङ्गिविर्वशी सग्स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टसि सोपा बाहुषुद्यूर्ध्वधन्वा प्रतिहिता विरस्तां बृहस्पते परिदीयारदेन रक्षोहा मित्रागुम् अपबाधमानः प्रभञ्जन्सेना प्रमृणो युधाजयन्नस्माकमेध्यवितारधानां गोत्रविदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसां यमगुं स जाता अनुवीरयद्वमिन्द्रगुं सखायोऽनुसगुं रवद्भम् बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सहमानवुग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रदमातिष्ठगोवितुम् अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्दवुग्रं महामनसा भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु द्वशेष्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानु देवा अवताहवेषु उद्धर्षयमगवन्नायुधान्युस्सत्तनां मामकानां महागुंसीम् उद्वृत्रहन् वाजिनान् युद्रधानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वनादृश्या यदा सदाम् अवसृष्टा परापतशरव्ये ब्रह्मसगुंसितां गच्छामित्रान् प्रविशमैषान् कञ्चनोच्चिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम्
उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु। ओ नमो भगवते रुद्राय आशुष्यशानो अप्रतिरधं कवचाय हुम्। ॐ प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्माजि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो नद्वितीयाय तस्त आकुस्ते रुद्रपशुस्तञ्जुषस्त्वेषसे रुद्रभागः सहस्रस्याम्बिकयां तञ्जुषस्व भेषजङ्गवेश्वाय पुरुषाय भेषजमदो अस्मभ्यं भेषजगुं सुभेषजै यदा सतीम् सुगम्मेशाय मेष्या अवा आम्बरुद्रमदिमह्यवदेवं त्र्यम्बकं यदा न श्रेयसक्करद्यदानो वशसक्करद्यदानः पशुमतक्करद्यदानो व्यवसाय यातु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवतदन्वापिनाकहस्तकृत्तिवासा प्रतिपूरुषमेककपालान्निर्वपति जाता एव प्रजा रुद्रान्निर्वधयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान्निर्वधयते एककपाला भवन्ति एकधैव रुद्रन्निर्वधयते नाभिघारयति यदभिघारयेतु अन्तरवचारुणगं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रन्निर्वधयते रुद्रो वा अपसुकाया आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्व्यन्दिश्यात् यमेव द्वेष्ठीं तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुष्ठे पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यानुं चतुष्पदे जुहूति एष वा अग्निना षड्बीषो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति ऋग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रन्निर्वदयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्ति यगुं हिनस्ति तयैवैनगुं सहसमयति बेहजङ्गव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो बेहजं करोति अवाम्बरुद्रमदिमहीत्याह आशिषमेवैतामासास्ते त्र्यम्बकयजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यदा जनय्यते वशङ्करोति तादृगेव ततो एष ते रुद्रभाग इत्यावनिरवत्यै एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते एस्माल्लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यञ्चरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति। ओ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट्। ॐ त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयस्त्वं पूषा विदतः पाशिनुत्मनाम् आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरण्यरूपमवसे कृणुध्वम् अग्निर्होतानि ससादाय जीयानुपस्थे मातुः सुरबाहुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्यां स आयुराघा सुरभिर्वसानो भद्रामकद्देवहूतिन्नो अद्य
अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन् सद्यो जज्ञानो विहीम्युद्यो अख्यदा रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनेकहोतरदोषावस्तोरेरिरे यज्ञयासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि दधिरे पावके तुभ्यन्ता अङ्गिरस्तमविश्वा सुक्षितय पृथको अग्ने कामाय ये मिरे अस्यामतङ्कामग्ने तवोत्यस्याम रयुगुं रयुवः सुवीरम् अस्याम वाजमभिवाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्टभारताग्नेऽद्युमन्तमाभरा वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नानदद्भिर्यविष्टः यः पावकपुरुतमः पुरूणि पृदोन्यग्निरनुयाति वर्वन्नो आयुष्टे विश्वतो धददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुद्धा अग्ने हविषो जुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षिताधिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्ठितिं दिवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सुनर्मना अजस्रमिन्दान येनञ्जरते स्वादीः शुचिपावकवन्द्योऽग्ने बृहद्विरोचसे त्वङ्घृतेभिराहुतः दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रिये रुचानः अग्निरमृतो अभवद्वयोभिर्यदेनं द्यौरजनयः सुरेताः आयदिशे नृपतिं तेज आनुत्सुशिरेतो निषक्तं द्यौरभीके अग्निस्सद्दमणवद्यैयुवानग्स्वादियं जनयः सोदयश्च स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभूतौ भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमावरद्युम्नः सप्रासहारयिं विश्वायच्छर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुंसि सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सोनो अस्यद्मसद्वा शक्रे अग्निर्जनुषाज्यमान्नं सत्वन्नवोर्जसनवोर्जन्धाराजेवजेरवृहेक्षे स्यन्तः अग्न आयोगुंसि पवस आसुवोर्जमिषञ्चनः आरे भादस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोषयाम् अग्ने पावकरोषिषा मन्द्रया देवजिह्वया आदेवान् वक्षियक्षिषां सनः पावकदीदिवोऽग्ने देवागुम् इहावः उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने सुषयस्तव शुक्राभ्राजन्तयीरते तव ज्योतिगुष्यक्षयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सत्तो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतः पाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्धा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं
द्वाविगुंसा त्रयोविगुंसेसस्रेध्वं त्रयोविगुंसाश्चतुर्विगुंसेसस्रेध्वं चतुर्विगुंसा पञ्चविगुंसेसस्रेध्वं पञ्चविगुंसा षड्विगुंसेसस्रेध्वं षड्विगुंसा सप्तविगुंसेसस्रेध्वं सप्तविगुंसा अष्टाविगुंसेसस्रेध्वं अष्टाविगुंसा एकान्नत्रिगुंसेसस्रेध्वं एकान्नत्रिगुंसास्त्रिगुंसेसस्रेध्वं त्रिगुंसा एकत्रिगुंसेसस्रेध्वं एकत्रिगुंसा द्वात्रिगुंसेसस्रेध्वं द्वात्रिगुंसा त्रयस्त्रिगुंसेसस्रेध्वं देवा आस्त्रिरेकादशास्त्रस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवर्त्मानवत्तरसत्त्वानः यत्काम इदं जुहूमि तन्मे समृध्यतां वयुग्गस्यामपतयोरयीणाम् ॐ भूर्भुवस्वः स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रियमिस्त्र्यस्त्राय पटु ॐ भूर्भुवः सुवरोमिति दिग्बन्धः ॐ आगुंसत्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिषदतिर्धुरो न सतु मृषद्वरसदृतसब्जो मसदब्जा गोजारुतजा अध्रिजारुतं बृहतु प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमकुचरो गिरिष्टाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां त्र्यम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं दधातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां वरसा नमः ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवह ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवह सबुद्ध्या उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवह दृष्ट्या नमः ॐ महीद्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां विपृतान्नो भरीमभिः मनसा नमः ॐ उपस्वासय पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतु सदुन्धुभे सजोरिन्द्रेण देवैर्दूराद्दवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नम भुक्तिं विधेमां पद्भ्या नमः ॐ याते अग्ने रुद्रयातनोस्तयास्तम् ॐ याते अग्ने रुद्रयातनोस्तयानः पाहि तस्या आस्ते स्वाहा याते अग्ने यासया रजासया हरासया तनोर्वर्षिष्ठा गह्वरेष्ठोग्रं वचो अपावदीं त्वेषं वचो अपावदीगुं स्वाहा कराभ्या नमः ॐ यमै यमप्रस्तरमाहि सेधाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आः कविशस्तावहन्त्वेनाराजन् हविषा मादयस्व करणाभ्या नमः उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां करणाभ्यां प्रणामोऽष्टाङ्ग उच्यते ॐ शान्तिः शान्तिः शान्तिः।